अथ श्रीलक्ष्मी अष्टकम्। यस्या कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुरास्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालदो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहात् विष्णोः सा लक्ष्मीर्मे प्रसीदतु। देशदस्कालदस्सैव समौ व्याप्तसदेनया तदाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिप्यो दिगम्पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलय यस्य ममतकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्याभियज्ञानमिषादन्यत्र सर्वथा समस्तु वस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता दुया सा लक्ष्मीर्मे तदात्विष्टं ऋजुसंकसमर्जिता। एतल्लक्ष्म्यष्टकं पुण्यं यः नरः भक्तिज्ञानादिलपदे सर्वान् कामानवाप्नुयात्। वैष्णवेभ्यः प्रसादव्य मेधस्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्मः भवेत्। इति श्री यदुपताचार्या कृतं श्रीलक्ष्मी अष्टकं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।